ఓం త్ర్యంబకం యజామహే సుగంధిం పుష్టివర్ధనం ఉర్వారుకమివ బంధనాన్ మృత్యోర్ముక్షీయమామృతాతు यो रुद्रो अग्नो यो अप्सुज ओषधीषु यो रुद्रो विश्वाभवनाभिवेश तस्मै रुद्राय नमो अस्तु अपैतु मृत्युरमृतम् न आगनु वैवस्वतो नो अभयम् कृणोतु पर्णम् वनस्पतेर्वाभिनश्चीयताग्मुरैश्चताम् नश्यतीपतिः परम् मृत्यो अनुपरे हि पन्थाम् यस्ते स्व इतरो देवजानातु चक्षुष्मते संगते ते ब्रवीभ्यमानः प्रजागमुरीरिषो मोतवीरान् अस्मे रुद्रामिहना पर्वतासो वृत्रहत्ये भरहूतु सजोषाः यस्यंसतेस्तु वतेधाजिपद्य इन्द्रज्येष्ठा अस्मान् अवन्तु देवाः एते सहस्रमयितम् पासा मृत्यो मर्त्याजहन्तवे तान् यज्ञश्च मालिजासब्बानवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानाम् गन्धिरसिरुद्रोमापि शान्तकः तेनान्येनाप्याजस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् सर्वेषाम् सर्वापमृत्युर्नश्यतु आयुर्वर्धताम् ॐ शान्तिः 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 ॐ भूः प्रपद्ये भुवः प्रपद्ये स्वः प्रपद्ये भूद्भुवः स्वः प्रपद्ये ब्रह्म प्रपद्ये ब्रह्मकोशम् प्रपद्ये अमृतम् प्रपद्ये अमृतकोशम् प्रपद्ये चतुर्जालम् ब्रह्मकोशम् यम् मृत्युर्नावपस्थितम् प्रपद्ये देवान् प्रपद्ये देवपुरम् प्रपद्ये वरीवृतो ब्रह्मणा ब्रह्मणाहम् तेजसा कश्यपस्य यस्मै नमस्तच्छिरो धर्मो मूर्धानम् ब्रह्मोत्तराहणिर्यज्ञोधरा विष्णुर्हृदयगम् संवत्सरः प्रजननमश्विनौ पूर्वपादा वक्रिर्मध्यम् मित्रावरुणा वपरपादावग्निः पुच्छस्य प्रथमम् काण्डम् तत इन्द्रः ततः प्रजापतिरभयम् चतुर्थम् सवा एष दिव्यस्याक्वरः शिशुमारस्तम् हय एवम् वेदापपुनर्मृत्युम् जयति जयति स्वर्गम् लोकम् नाध्वनि प्रमीयते नाग्नौ प्रमीयते नाप्सु प्रमीयते नानपद्यः प्रमीयते लघ्वान्नो भवति ध्रुवस्त्वमसि ध्रुवस्यक्षितमसि त्वम् भूतानामधिपतिरसि त्वम् भूतानागुश्रेष्ठोऽसि त्वाम् भूतान्युपपर्यावर्तन्ते नमस्ते नमः सर्वम् ते नमो नमः शिशुकुमाराय नमः ॐ नमः प्राच्यै दिशेजाश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमो दक्षिणायै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमः प्रतीच्यै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमः उदीच्यै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमः ऊर्ध्वायै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमो धरायै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमो वान्तरायै दिशे याश्च देवता एतस्याम् प्रतिवसन्त्येताभ्यश्च नमो नमो गङ्गायमुनयोर्मध्ये ये वसन्ति ते मे प्रसन्नात्मानश्चिरञ्जीवितम् वर्धयन्ति नमो गङ्गायमुनयोर्मुनिभ्यश्च नमो नमो गङ्गायमुनयोर्मुनिभ्यश्च नमः।